नमस्ते। अद्यतन संस्कृतवार्ताः श्रावयितुं भवतां पुरतः उपस्थितः अस्ति डॉक्टर राजेन्द्र प्रसादः। संस्कृतभारती ग्रीष्मकालस्य विरामदिनानि पुरस्कृत्य प्रतिवर्षम् इव अस्मिन् वर्षे अपि प्रबोधनवर्गः नाम 10 दिनात्मक आवासीय शिबिरं चालयन्ती अस्ति। तस्मिन् शिबिरे रात्रौ अनौपचारिककार्यक्रमे छात्राः संस्कृतेन तेषां सम्भाषणकौशलं प्रदर्शितवन्तः। तानि चित्राणि इदानीं वयं पश्यामः। हरि ओम। मम नाम सुधाकरः। अहं ग्रीष्मकाले वर्गेषु संस्कृतभाषणं सम्भाषणं कर्तुम् आगतवान्। अहम् एक सुभाषितं वदामि, शृणोतु। पिबन्ति नद्यः स्वयमेव नाम्भः, स्वयं न खादन्ति फलानि वृक्षाः, नादन्ति सस्यं खलु वारिवाः, परोपकाराय सतां विभूतयः। एषः एकः सुभाषितम्। अर्थः, नदीषु जलं भवति न? नदीषु जलं भवति, किन्तु नद्यः जलं न पिबन्ति। वृक्षेषु फलानि भवन्ति, किन्तु वृक्षाः स्वयमेव न खादन्ति। जलवर्षणेन सस्यानि वर्धयन्ति, किन्तु मेघाः वारिवाहाः सस्यानि न खादन्ति। एवमेव सत्पुरुषाः तेषां सम्पदानां धनानां च परोपकारार्थम् एव निर्वहणं कुर्वन्ति, परोपकारार्थम् एव त्यजन्ति, स्वयमेव न निर्वहणं कुर्वन्ति। अत एव वयं सर्वे परोपकाराय किञ्चित् कार्यं कुर्मः। धन्यवादः। मम नाम सुधाकरः। अहम् एक गीतं गायामि। आत्मनिर्भर भारतं परमवैभवपूरितं नित्यनूतन कान्ति संयुत शक्तसुन्दर भारतम्। आत्मनिर्भर भारतं परमवैभवपूरितं नित्यनूतन कान्ति संयुत शक्तसुन्दर भारतम्। विश्ववैभवकारकं सकलशान्तिविधायकं ज्ञानविज्ञानैकविधय स्वप्रकाशित भारतम्। हर्षदर्शन सौरभं भवरुजापरिहारकं पाञ्चभौतिक पाञ्चकौशिक लोकसंग्रहमक्षयम्। अन्नमौषधमम्बरं च शिक्षणं सुविचारितं सर्वलक्ष्यं कल्पतामत भवतु भेदोत्सर्जनम्। आत्मनिर्भर भारतं परमवैभवपूरितं नित्यनूतन कान्ति संयुत शक्तसुन्दर भारतं। शक्तसुन्दर भारतं, शक्तसुन्दर भारतं। धन्यवादः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय
नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। स्फुरति स्फुरति नक्षत्रं स्फुरति स्फुरति नक्षत्रं चित्रविचित्रं नक्षत्रं चित्रविचित्रं नक्षत्रं दूरे दूरे आकाशे दूरे दूरे आकाशे वज्रमिव प्रकाशते वज्रमिव प्रकाशते। నమస్తే. సంభాషణ సంస్కృతం, సంస్కృత భాషా సాహిత్యం, సంస్కృత భాషా గురు శిష్యుల వికాసం కోసం మరియు అన్ని ప్రభుత్వ ప్రైవేటు విద్యారంగాలలో సంస్కృత భాషను ప్రవేశపెట్టే ప్రభుత్వ జీవోల సముపార్జన కోసం భారతదేశంలోనే ప్రప్రథమంగా ఆవిర్భవించిన సంభాషణ సంస్కృతం వార్తావాహిని, న్యూస్ ఛానల్ మరియు పత్రికా వికాసం కోసం మీ వంతు ఆర్థిక సహాయం చేయడం విస్మరించకండి. ధన్యవాదాలు.